कदाचित् सम्भविष्यति तस्मानुमी तन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च भक्त्या परं दत्तेन महत् उपसर्गादेशान्तु महामारीतमुत्सवन्ने तथादिवतमुत्पादं माहात्म्यं गमयन् ममस्त यत्रे दत्तकृते सम्यं नित्यमायतने मम तदा सत्यमोक्ष्यामि सान्निध्यं दत्तमेत्युदं बलिप्रदाने पूजाय मुक्तिकारे बहोत्सवे करममे तन्माहात्म्यम् उच्चार्यं श्यामे वचस्व जानता वापि बलिपूजां यथा कृतं तथेक्षिष्याम्यहं प्रीत्या वन्यः तथा कृतं सत्काले महापूजा क्रियते या च वार्षिकी तस्याममे तन्माहात्म्यं दत्त्वा भक्तसमन्वितस्व करबाधान्मुक्त धनधान्यसुतान्वितः मनुष्यमत्प्रसादेन भविष्यति संशयस्व कृत्वा ममे तन्माहात्म्यम्